गुप्त शत्रु का महाविनाशक 11 मुखी हनुमान जी का यह उग्र तांत्रिक मंत्र बजाकर एक बार भी सुन लिया तो आपका शत्रु जहां भी है वहीं नष्ट हो जाएगा। क्योंकि सबसे खतरनाक वह युद्ध होता है जिसमें शत्रु सामने न हो, बल्कि अंधेरे में छिपकर आपकी जड़ों पर वार कर रहा हो। आज 11 मुखी हनुमान जी का यह अतुलित तेज पुंज मंत्र उन तमाम छिपे हुए दुश्मनों के लिए काल की गर्जना है। भक्तों, बजरंग बली का यह एकादश मुखी स्वरूप आपके उन सभी दुष्ट शत्रुओं को खोज निकालेगा जिन्हें आप देख नहीं सकते। इस मंत्र की शक्ति ऐसी है कि आपका गुप्त शत्रु जहां भी है वहीं नष्ट हो जाएगा, यानी उसकी कुटिल योजनाएं और उसका घमंड वहीं ढेर हो जाएगा। यह मंत्र साक्षात वज्र कवच है जो हवा में तैरते हुए तांत्रिक प्रहारों और ईर्ष्या के विष को सोकर उसे वापस शत्रु की ओर मोड़ देता है। यदि आप भी महसूस करते हैं कि कोई अनजानी शक्ति आपकी तरक्की को रोक रही है या आपके हंसते खेलते परिवार को किसी की नजर लग गई है, तो इस भीम पराक्रम का आह्वान जरूर करें। भक्तों, इस दिव्य शक्ति से वे सभी दुष्ट शत्रु एक साथ परास्त हो जाएंगे जो मित्र का मुखौटा पहनकर आपकी गुप्त बातें दुश्मनों तक पहुंचाते हैं, जो अंधेरे में बैठकर आप पर तांत्रिक अभिचार और मूठ चलाते हैं, जो आपके कर्म क्षेत्र और व्यापार को बांधने के लिए षड्यंत्र रचते हैं, जो समाज में आपकी प्रतिष्ठा को धूमिल करने के लिए झूठ का जाल बुनते हैं, जो अदृश्य छाया बनकर आपके स्वास्थ्य को नुकसान पहुंचाते हैं, जो प्रगति के मार्ग में अपरिज्ञात अरिष्ट यानी अचानक संकट पैदा करते हैं, और वे द्रोही जो आपके यश को ईर्ष्या की आग में जलाना चाहते हैं। अगर आप इन सभी दुष्ट शत्रुओं से शीघ्र मुक्ति पाना चाहते हैं तो नियम के अनुसार 11 मुखी हनुमान जी का ध्यान करें और अपनी समस्त चिंताओं को उनके चरणों में अर्पित कर इस मंत्र उच्चारण पाठ को बजाकर संख्या के अनुसार पूरा 108 बार सुने। 11 मुखी हनुमान जी के इस दिव्य मंत्र की ज्वाला आपके अज्ञात बैरियों की बुद्धि और उनके सामर्थ्य को अभी इसी क्षण से समूल उन्मूलित करना और दसों दिशाओं में आपकी विजय का मार्ग आलोकित करना प्रारंभ कर देगी। भक्तों, सच्ची श्रद्धा भाव से पूरा श्रवण करें। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति अस्तंभय अस्तंभय मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति अस्तंभय अस्तंभय मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति अस्तंभय अस्तंभय मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व सर्वदुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व सर्वदुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृत विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनाम च कुटिल कार्यम झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारम छेदय छेदय अदृश्य बाधाम घोर अभिचार जालम प्रकृति विद्वेषम विषम च तत्क्षणम शोषय शोषय। शत्रु बुद्धिम शत्रु सामर्थ्यम तस्य सर्व दुष्ट चिंतनम च समूलम उन्मूलय उन्मूलय। दस दिशासु मम यशः शरीरम कर्म क्षेत्रम च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जाम च सर्वतः निष्प्रभम कुरु कुरु मम जीवनम निरापदम कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम्। समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व सर्वदुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ क्रौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व सर्वदुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम ह्रीम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं परकृत विद्वेषं विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व सर्वदुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ॐ करौं धूम ह्रीं अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय। मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालं प्रकृति विद्वेषं विषं च तत्क्षणं शोषय शोषय। शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व दुष्ट चिंतनं च समूलम उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। ओम करौम धूम हिरिम अतुलित तेज पुंजाय भीम पराक्रमशालिने घोर कष्ट विनाशाय एकादश वदनाय सर्वगुप्त रिपु निषूदनाय मम अज्ञात वैरिणः तस्य सकल योजनां च कुटिल कार्यं झटिति स्तंभय स्तंभय मम तांत्रिक प्रहारं छेदय छेदय अदृश्य बाधां घोर अभिचार जालम परकृत विद्वेषम विषम च तत्क्षणं शोषय शोषय शत्रु बुद्धिं शत्रु सामर्थ्यं तस्य सर्व सर्वदुष्ट चिन्तनं च समूलम् उन्मूलय उन्मूलय। दश दिशासु मम यशः शरीरं कर्म क्षेत्रं च दिव्य तेजसा प्रदीप्तम प्रदीप्तम अप्रिज्ञात अरिष्टम प्रगति अवरोधक ऊर्जां च सर्वतः निष्प्रभं कुरु कुरु मम जीवनं निरापदं कुरु। अभेद वज्र कवच बंधनेन मम सर्वतः प्रपातु प्रपातु स्वाहा। यदि आप सदैव गुप्त शत्रुओं की चालों से ऊपर रहकर वैभवशाली जीवन जीना चाहते हैं तो आप सही कर्म करते रहें और संकट मोचन के इस प्रचंड मंत्र पर अडिग विश्वास रखकर 51 या 108 दिन तक नित्य दिन एक बार नियमित श्रवण करें। वीडियो को लाइक, शेयर और चैनल को सब्सक्राइब कर इस दरबार की घंटी को अवश्य बजाएं। धैर्य रखें, 11 मुखी हनुमान की यह अमोघ कृपा आपके हर गुप्त शत्रु का अस्तित्व मिटाकर आपकी सुरक्षा शीघ्र सुनिश्चित करेगी। भक्तों।